ओं देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सानो मन्द्रशमूर्जन्नुहानादेनुर्वागस्मान्नुपसुष्टुतैतो अयं मुहूर्तस्सु मुहूर्तो अस्तु हस्तं प्रक्षाल्य आचम्यां केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शङ्करशनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः निरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः उत्तिष्ठन्तोः भूतपिशाचाः एते वर्गाः एतेषामवरोधेन ब्रह्मकर्म समारभेत् गायत्रीप्राणायामे विनियोगः अम्बुः आपो ज्योतिरसोमृतं ब्रह्मभूर्भुवस्वरोम् श्री गोविंद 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 श्री परमेश्वर मध्यस्य श्री परमेश्वर प्रीत्यर्थं शुभाभ्यां शुभे शोभने मुहूर्ते अद्य पृथिव्यां जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुव्यप्रदेशे कृष्णागोदावर्योर्मध्यदेशे समस्तदेवता ब्राह्मण हरिहरगुरुचरणसन्निधौ अस्मिन् वर्तमानवेर्गचन्द्रमानेन फस्तु श्रीक्रोधिनाम संवत्सरे त्रयोदशां कृष्णपक्षे पुष्यमासे शुभवासरे नक्षत्रकर्णे शुभयोगे एवं गुणविशेषणविशिष्टायां शुभतिथौ अस्माकं कौण्डिन्यसुगोत्रोद्भवस्य नारायणं चक्रवर्तीनामधेयस्य ललितानामधेयस्य साईकिरण्नामधेयस्य विजयदुर्गानामधेयस्य नागश्रीविद्यानामधेयस्य साईचरण्नामधेयस्य साकुटुम्बानां भारद्वासगोत्रोद्भवस्य शिवराङ्गट्टिनामधेयस्य आदिलक्ष्मीनामधेयस्य कामेश्वरीनामधेयस्य श्वेतानामधेयस्य साकुटुम्बानां वसिष्ठगोत्रोद्भवस्य वेङ्कटश्रीनिवासनामधेयस्य बालगायत्रीदेवीनामधेयस्य अनीशनामधेयस्य प्रणवनामधेयस्य साकुटुम्बानां मादुट्लगोत्रोद्भवस्य अनिलरेड्डिनामधेयस्य अर्चनानामधेयस्य श्रीजानामधेयस्य गौरीनामधेयस्य राहुलनामधेयस्य साकुटुम्बानां सुनिगलगोत्रोद्भवस्य नागमल्लीश्वररावनामधेयस्य धनलक्ष्मीनामधेयस्य अनीशनामधेयस्य ऐश्वर्यानामधेयस्य अविनाशनामधेयस्य साकुटुम्बानां भारद्वासगोत्रोद्भवस्य पवनकुमारनामधेयस्य कौण्डिन्यसगोत्रोद्भवस्य कनकाद्रिशास्त्रनामधेयस्य सूर्यमहालक्ष्मीनामधेयस्य रविशास्त्रीनामधेयस्य शुभदीप्तिनामधेयस्य साकुटुम्बानां श्रीवत्सगोत्रोद्भवस्य वेङ्कटराघकिरण्नामधेयस्य सूर्यशैलेशनामधेयस्य अन्नपूर्णनामधेयस्य श्रीदत्तानामधेयस्य भुवनेश्वरीनामधेयस्य रविसायनामधेयस्य साकुटुम्बानां काश्यपसगोत्रोद्भवस्य विजयरामकृष्णनामधेयस्य उषाराणीनामधेयस्य साईसुदर्शननामधेयस्य काश्यप श्रीविद्यानामधेयस्य श्रीनिवासनामधेयस्य साकुटुम्बानां भारद्वासगोत्रोद्भवस्य वेङ्कटरमणरावनामधेयस्य सिद्धान्तनामधेयस्य स्वामीनामधेयस्य भारद्वाजनामधेयस्य कौण्डिन्यसगोत्रोद्भवस्य सुधाकरनामधेयस्य प्रियांकनामधेयस्य वेन्नकुलगोत्रोद्भवस्य अमरेन्द्रनामधेयस्य पद्मावतीनामधेयस्य प्रतिभानामधेयस्य चिट्लालगोत्रोद्भवस्य सन्तोषकुमारनामधेयस्य भावनानामधेयस्य साकुटुम्बानां हरितसगोत्रोद्भवस्य विश्वनाथजयशङ्करनामधेयस्य गिरिजानामधेयस्य वेङ्कटविश्वेश्वरनामधेयस्य श्री अपर्णा शिवशङ्करनामधेयस्य विद्यारण्य भानुशिवनामधेयस्य शिरीषनामधेयस्य वेदस्वीनामधेयस्य मौक्तिकनामधेयस्य साकुटुम्बानां सुभीक्षगोत्रोद्भवस्य रामचन्द्रनामधेयस्य गीतानामधेयस्य प्रवीणकुमारनामधेयस्य सुनीतानामधेयस्य कार्तिकेयनामधेयस्य कल्याणरावनामधेयस्य साकुटुम्बानां बोडागोत्रोद्भवस्य गोवर्धननामधेयस्य चन्द्रनामधेयस्य शान्वीनामधेयस्य साम्यसायनामधेयस्य सुजयनामधेयस्य साकुटुम्बानां
विरिशट्लगोत्रोद्भवस्य वेणुनामधेयस्य वाणीनामधेयस्य श्रीवर्धननामधेयस्य श्रीविभानामधेयस्य साकुटुम्बानां कौंडिन्यसगोत्रोद्भवस्य पाशं महेन्द्रगौडनामधेयस्य बिन्दुशिवासगौडनामधेयस्य महातेजस्वीनामधेयस्य श्रीवृषिकेशदत्तनामधेयस्य सहकुटुम्बानां रमावद्गोत्रोद्भवस्य लक्ष्मीहनुमन्नामधेयस्य चिरन्तेजनामधेयस्य सहकुटुम्बानां पुरीपालगोत्रोद्भवस्य श्यामलम्मनामधेयस्य उमामहेशनामधेयस्य शशाङ्कनामधेयस्य कनिष्कनामधेयस्य सहकुटुम्बानां श्रीशट्लगोत्रोद्भवस्य रमेशनामधेयस्य श्रीवाणीनामधेयस्य विशालाक्षीनामधेयस्य भव्यानामधेयस्य सहकुटुम्बानां शौनकसगोत्रोद्भवस्य सुब्रह्मण्यनामधेयस्य करुणानामधेयस्य हरिप्रज्वलनामधेयस्य सुजयनामधेयस्य श्रीपादनामधेयस्य सहकुटुम्बानां नृसिंहमल्लगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य सृजन्नामधेयस्य मार्कण्डेयगोत्रोद्भवस्य सुधाकरनामधेयस्य चन्द्रकलानामधेयस्य सहकुटुम्बानां कौंडिन्यसगोत्रोद्भवस्य रविनामधेयस्य सुनीतानामधेयस्य भव्यतेजनामधेयस्य सहकुटुम्बानां सदृशिगोत्रोद्भवस्य वेङ्कटेशनामधेयस्य चन्द्रकलानामधेयस्य राजेशनामधेयस्य सुरेशनामधेयस्य राकेशनामधेयस्य सहकुटुम्बानां मूलकुलगोत्रोद्भवस्य मल्लिकार्जुननामधेयस्य राजकलानामधेयस्य दीपकनामधेयस्य सहकुटुम्बानां काशीगोत्रोद्भवस्य विष्णुमूर्तिनामधेयस्य नागमणिनामधेयस्य श्रावणीनामधेयस्य दीपिकानामधेयस्य नागलतानामधेयस्य शिवकुमारनामधेयस्य सहकुटुम्बानां कौंडिन्यसगोत्रोद्भवस्य रामप्रसादनामधेयस्य मंजुलराणीनामधेयस्य लक्ष्मीनरसिंहमूर्तिनामधेयस्य सहकुटुम्बानां रामाञ्जलगोत्रोद्भवस्य वेङ्कटाच्युतरामनामधेयस्य श्रीलतानामधेयस्य हर्षिकानामधेयस्य अर्जुक्नामधेयस्य सहकुटुम्बानां पगडिपालगोत्रोद्भवस्य सतीशरेड्डिनामधेयस्य काव्यानामधेयस्य अभिररेड्डिनामधेयस्य आद्विकरेड्डिनामधेयस्य श्रीधरनामधेयस्य राजेश्वरीनामधेयस्य सहकुटुम्बानां काश्यपसगोत्रोद्भवस्य कृष्णनन्दनरावनामधेयस्य वेङ्कटनामधेयस्य नागलक्ष्मीनामधेयस्य वेङ्कटनामधेयस्य पुष्करनिखिलनामधेयस्य सहकुटुम्बानां कामोकायण विश्वामित्र गोत्रोद्भवस्य किरणशर्मनामधेयस्य वेङ्कटनामधेयस्य नागशेषमनामधेयस्य नागमणिनामधेयस्य कार्तिकेयनामधेयस्य सहकुटुम्बानां मादुट्लगोत्रोद्भवस्य अनिलरेड्डिनामधेयस्य अर्चनानामधेयस्य श्रीजानामधेयस्य गौरीराहुलनामधेयस्य सहकुटुम्बानां पशुपनेटिगोत्रोद्भवस्य रामुनामधेयस्य सुमलतानामधेयस्य सात्विकनामधेयस्य विशालाक्षीनामधेयस्य चन्द्रशेखरनामधेयस्य सुनीतानामधेयस्य वर्षितनामधेयस्य श्रीवर्षनामधेयस्य श्रीमान्कुमारनामधेयस्य कवितानामधेयस्य प्रणतिनामधेयस्य दिवितानामधेयस्य सहकुटुम्बानां बिग्गालगोत्रोद्भवस्य नागराजनामधेयस्य पद्मनामधेयस्य मणिकुमारनामधेयस्य दिव्यमोनिकानामधेयस्य सहकुटुम्बानां शौनकसगोत्रोद्भवस्य सुब्रह्मण्यनामधेयस्य करुणानामधेयस्य हरिप्रज्वलनामधेयस्य सजयनामधेयस्य श्रीपादनामधेयस्य सहकुटुम्बानां वर्धुलसगोत्रोद्भवस्य रविरामकृष्णशर्मनामधेयस्य रमादेवीनामधेयस्य साई कौशिकशर्मनामधेयस्य साईकीर्तननामधेयस्य सहकुटुम्बानां लोहितसगोत्रोद्भवस्य चिन्तपल्ली फणिभूषणशर्मनामधेयस्य कृष्णवेणीनामधेयस्य नीललोहितनामधेयस्य कौशलनामधेयस्य कपर्तीनामधेयस्य सहकुटुम्बानां भारद्वासगोत्रोद्भवस्य रेणुकाबाईनामधेयस्य आनन्दसिंहनामधेयस्य निहारिकानामधेयस्य परिमलनामधेयस्य वैभवनामधेयस्य सुरेन्द्रनामधेयस्य अनोत्सिंहनामधेयस्य सहकुटुम्बानां कौंडिन्यसगोत्रोद्भवस्य रमेशकुमारगौडनामधेयस्य राधिकानामधेयस्य विवेकवर्धननामधेयस्य सौम्यानामधेयस्य सहकुटुम्बानां श्रीवत्सगोत्रोद्भवस्य शशाङ्ककुमारनामधेयस्य वैनोलगोत्रोद्भवस्य वेङ्कटराजरेड्डिनामधेयस्य पराशरसगोत्रोद्भवस्य
प्रकाशशर्मनामधेयस्य श्रीपूर्णनामधेयस्य श्रीहर्षितनामधेयस्य श्रीसात्विकनामधेयस्य सहकुटुम्बानां बलिशट्लगोत्रोद्भवस्य रेवन्नामधेयस्य अनितानामधेयस्य आराध्यानामधेयस्य सहकुटुम्बानां पुरुणोलगोत्रोद्भवस्य कृष्णारावनामधेयस्य रजितानामधेयस्य विनयकुमारनामधेयस्य अनितकुमाररेड्डिनामधेयस्य सहकुटुम्बानां कोणुल्लगोत्रोद्भवस्य प्रकाशनामधेयस्य सहकुटुम्बानाम् उपनोलगोत्रोद्भवस्य पुरुषोत्तमरेड्डिनामधेयस्य दीप्तिकानामधेयस्य अनेकनामधेयस्य त्रिशानामधेयस्य सहकुटुम्बानां ग्रन्थशिलगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य पराशरगोत्रोद्भवस्य प्रकाशशर्मनामधेयस्य श्रीपूर्णनामधेयस्य श्रीहर्षितनामधेयस्य श्रीसात्विकनामधेयस्य सहकुटुम्बानां शिवगोत्रोद्भवस्य साईबाबानामधेयस्य साईरवलिनामधेयस्य सहकुटुम्बानां मलिशट्लगोत्रोद्भवस्य रेवन्नामधेयस्य अनितनामधेयस्य आराध्यानामधेयस्य सहकुटुम्बानां कौण्डिन्यसगोत्रोद्भवस्य प्रवीणकुमारनामधेयस्य सहकुटुम्बानां हरितसगोत्रोद्भवस्य पृथ्वीराजनामधेयस्य शालिनीनामधेयस्य सहकुटुम्बानां श्रीवत्सगोत्रोद्भवस्य शिवप्रसादनामधेयस्य श्रीनागवल्लीनामधेयस्य साईमधुवर्षितनामधेयस्य वेङ्कटसूर्यहर्षनामधेयस्य साई अमितचन्द्रनामधेयस्य सहकुटुम्बानां रघुकुलगोत्रोद्भवस्य शरत्कुमारनामधेयस्य रमादेवीनामधेयस्य सहकुटुम्बानां हरितसगोत्रोद्भवस्य वेङ्कटरमणमूर्तिनामधेयस्य जनार्दनम्मनामधेयस्य सत्यनारायणमूर्तिनामधेयस्य पद्ममाधुरीनामधेयस्य सहकुटुम्बानां हरितसगोत्रोद्भवस्य श्रीहरिकेशवनामधेयस्य श्रीहरिकेशव परब्रह्मनामधेयस्य जयसुधानामधेयस्य सहकुटुम्बानां लोहितसगोत्रोद्भवस्य प्रभाकरशर्मनामधेयस्य मञ्जुलानामधेयस्य सहकुटुम्बानां चरगुणोलगोत्रोद्भवस्य सावित्रम्मनामधेयस्य पद्मारेड्डिनामधेयस्य वसन्तानामधेयस्य प्रतीकरेड्डिनामधेयस्य शशाङ्कनामधेयस्य विशाखरेड्डिनामधेयस्य सहकुटुम्बानां कामोकावनविश्वामित्रऋषिगोत्रोद्भवस्य सत्यनारायणरावनामधेयस्य पद्मावतीनामधेयस्य वेङ्कटनामधेयस्य रमणमूर्तिनामधेयस्य इंदिरादेवीनामधेयस्य लक्ष्मीनारायणनामधेयस्य गुरुनाथरावनामधेयस्य लीलावतीनामधेयस्य राघवेन्द्रनामधेयस्य सुब्बलक्ष्मीनामधेयस्य महालक्ष्मीनामधेयस्य सत्यश्रुतिनामधेयस्य रविशङ्करनामधेयस्य सत्यपाविनीनामधेयस्य कृष्णमोहननामधेयस्य मधुसूदनरावनामधेयस्य गायत्रीनामधेयस्य पद्मप्रियानामधेयस्य सहकुटुम्बानां पद्मनोल्लगोत्रोद्भवस्य परमेश्वररेड्डिनामधेयस्य श्रीलतानामधेयस्य नवतेजरेड्डिनामधेयस्य लीलारेड्डिनामधेयस्य यल्लम्मनामधेयस्य सहकुटुम्बानां कौशिकसगोत्रोद्भवस्य नागेन्द्रशर्मनामधेयस्य दीपिकानामधेयस्य अनूह्यानामधेयस्य मणितेजशर्मनामधेयस्य सहकुटुम्बानां पगडिपालगोत्रोद्भवस्य तोटरविकुमारनामधेयस्य संध्याराणीनामधेयस्य वसिष्ठगोत्रोद्भवस्य विश्वान्तराजनामधेयस्य हेमलतानामधेयस्य सूरजभानुनामधेयस्य स्नेहानामधेयस्य सहकुटुम्बानां पगडिपालगोत्रोद्भवस्य रविकुमारनामधेयस्य संध्याराणीनामधेयस्य विशाखानामधेयस्य सहकुटुम्बानां क्षेमस्थैर्यधैर्यविजयायुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थं चन्द्रमौलेश्वरस्वामी देवता संपूर्ण अनुग्रहता सिद्ध्यर्थं श्रीलतावरात्रिपुरसुन्दरी देवता संपूर्ण अनुग्रहता सिद्ध्यर्थं प्रातःकाल श्री चण्डीचन्द्रमौलेश्वरस्वामी देवता श्रीलतावरात्रिपुरसुन्दरी देवता पूजनं च करिष्ये। सुमुखे विष्णुकण्ठेर्धमाशुता मूले तत्ततो ब्रह्म मध्ये मातृगणाशुता कुक्षौ दुधागरा सर्वे सप्तदीपावसुन्दरा ऋग्वेदुर्वेदसामवेदो दर्वण अंगैसहिता सर्वे कलुषाम्बुशमाशुता आयान्तु पूजार्थं दुर्दक्षयकारक गंगे जमुने च गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमे भागीरथेति विख्याता पञ्चगङ्गाः प्रकीर्तिताः।
देवानंद संप्रोक्ष्य पूजाधर्म संप्रोक्ष्य आत्मानं संप्रोक्ष्य तदंगेन श्री महागणाधिपति देवता पूजनं च करिष्ये। उपचारिक स्नानम् आपोष्टामयो भुवस्थान ऊर्जेत दातन महेरणाय दक्षसे यो वश्योतमूर्तः तस्य भाद्यते अनः उशतीरिव मातरः तस्मात् अरङ्गमावपो यस्य क्षयाय जन्वद आपो जनयताचनः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावा संस्मरे नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं च दाष्टकं नवमं फालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजनाननं द्वादशैतानि नामानि संयम्य पठेन्नरः न च विघ्नभयन्तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थिर्लभते विद्यं धनार्थिर्लभते धनं पुत्रार्थिर्लभते पुत्रं मोक्षार्थिर्लभते गतिं जपेद्गणपतिस्तोत्रं षाड्मिर्मस्य फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यां समर्पयेत् तस्य विद्या भवेत् सर्ववने गणेशस्य प्रसादतः। ओं निशुषेदगणपते गणेशत्वावानुर्विप्रातमं कवीनां नरदे त्वत्क्रीगते किञ्चनारे महामर्गं मागमं चित्रवच्च गणानान्त्वा गणपतिगे हवामहे प्रियाणान्त्वा प्रियपतिगे हवामहे निधीनान्त्वा निधिपतिगे हवामहे वसो मम पञ्चमृतम्। श्रीमहागणाधिपतये नमः। विष्णुर्विष्णुर्विष्णुर्विष्णुः ध्यानं वन्दे शम्भुमापतिं सुरगुरुं वन्दे जगत्कारकं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। आपातानलवस्थलां तपोवनब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमूलविलसत्पूर्णेन्दुवां तामृतैः अस्तोकार्वृतमेकमेशमहिषं रुद्राणवाकान् जपेत् ध्याये दीप्सितसिद्धये ध्रुवपदं विप्रोऽभिशम्पेत् शिवं ब्रह्माण्डव्याप्तदेवापसितैमरुजाभासमानभुजङ्गैः कण्ठे कालाकबर्धाः कलिशशिखलाक्षण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षमाला श्रुतिपुलाशाम्भवामूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितरिपवानः प्रयच्छन्तु सौख्यम्। शञ्च मे मयच्च मे प्रियञ्च मे न कामच्च मे सोमरसश्च मे भद्रञ्च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगच्च मे द्रविणञ्च मे यन्ताच मे दर्ताच मे क्षेमच्च मे दृश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञात्रञ्च मे सूच मे फसूच मे क्षीरञ्च मे लगच्च मर्दञ्च मे व्रतञ्च मे यश्मञ्च मे नामयच्च मे जीवादुच्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे शोषाच मे सुजिनञ्च मे। ओं नमो भगवते रुद्राय ओं नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यात इष शिवतमा शिवं बभूवते तनुः शिवाशरव्या यातवतया नो रुद्रमुडया याते रुद्रशिवातनो रघोरा पापगाशिनी त्वया नस्तनुवाशन्तमया गृहन्ताभिजाकसेः यामिषं गिरिहन्तहस्ते विपर्षस्नवे शिवां गिरित्रतां कुर्माहि गुंसेः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छामदामसि यथा नः सर्वमिज्जगत् यस्मकुं सुमना असत् अध्यवो जदतिवक्ता प्रथमो दैव्योऽभिषग् अहिगष्ट सर्वां जम्बजं सर्वाष्टयातु धान्यः असौ व्यस्ताम्रो अरुण उत बभ्रुस्सुमङ्गलः ये चेमागुं रुद्रापितो दिक्षुष्टिता सहस्रशोभैषागुं हेडहीमहे असव्यो वससर्पति नीलग्रीवो विलोहितः उदयनं गोप अदृशन्नदृशन्नुदहार्यः उदयनं विश्वाभूतानि सदुष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधो ये अस्य सत्त्वानो हन्तेभ्योऽकरन्नमः प्रमुञ्चदन्वनस्पमुभयोरार्त्नियोर्ज्यां यासते अस्य शवः पराता भगवो वप अवदत्यदनुस्त्वगुं सहस्राख्यशतेषु ते निषेर्य शल्यानां मुखा शिवो नः सुमना भव विद्यं तनुः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्य शव आबुरस्य निषङ्गदहे याते हेतर्मेडुष्टमहस्ते बभूवते तनुः तयास्मान् विश्मतस्ममयक्ष्मया परिभुज
नमस्ते अस्त्वायुधायान तदायुधृष्णवे उभाभ्याम् उत ते नमो बाहुभ्यां तव तन्वने परिते तन्वनो हेतिरस्मान् मृणक्तु विश्वतः अधो य इषदिस्तवारे अस्मन्निदेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो अरिकेशेभ्यः पशूनां पतये नमो नमस्तस्मिञ्जरागत्विषेमते पथीनां पतये नमो नमो बब्लुषाय विव्याधिनेन्नां पतये नमो नमो हरिकेशायोपवीतने पुष्टानां पतये नमो नमो पवस्य हेच्चे जगदां पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमस्तूताय हंचाय वनानां पतये नमो नमो रोहितायस्तपतये वृक्षाणां पतये नमो नमो मन्त्रणे वाणिजाय कक्षानां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृष्णवेताय दावते सत्त्वनां पतये नमः नमस्तहमानाय निव्याधिन व्याधिनीनां पतये नमो नमः ककुबाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिन इषधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः स्त्रिकाविभ्यो जिगागुंसद्भ्यो मुष्टनां पतये नमो नमो सिमभ्यो नक्तन्तरभ्यः प्रकृन्दानां पतये नमो नमः उष्णेशने गिरिचरायुकुलुञ्जानां पतये नमो नमः इषमद्भ्यो तन्वाविभ्यष्टभो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यष्टभो नमो नमः आयच्छभ्यो विसृजद्भ्यष्टभो नमो नमोऽस्यद्भ्यो विध्यद्भ्यष्टभो नमो नमः आसेनेभ्यश्चयानेभ्यष्टभो नमो नमः स्वपद्भ्यो जाग्रद्भ्यष्टभो नमो नमः शिष्टद्भ्यो दावद्भ्यष्टभो नमो नमः स्वभाभ्यस्वापतिभ्यष्टभो नमो नमः अश्वेभ्यो अश्वपतिभ्यष्टभो नमः नमः व्याधिनीभ्यो विविद्यन्तेभ्यष्टभो नमो नमः उगणाभ्यस्रुगुम्मतेभ्यष्टभो नमो नमः गृत्सेभ्यो गृत्सपतिभ्यष्टभो नमो नमो व्रातेभ्यो व्रातपतिभ्यष्टभो नमो नमो गणेभ्यो गणपतिभ्यष्टभो नमो नमो विरूपेभ्यो विश्वरूपेभ्यष्टभो नमो नमो महद्भ्यः क्षुल्लकेभ्यष्टभो नमो नमो रथेभ्यो रथेभ्यष्टभो नमो नमो रथेभ्यः रथपतिभ्यष्टभो नमो नमः सेनाभ्यः सेनानिभ्यष्टभो नमो नमः शत्रुभ्यः संग्रहेतभ्यष्टभो नमो नमस्तक्षभ्यो रथकारेभ्यष्टभो नमो नमः कुलालेभ्यः कर्मारेभ्यष्टभो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यष्टभो नमो नमः यशकृद्भ्यो तन्वगर्भ्यष्टभो नमो नमः मृगयभ्यश्वनिभ्यष्टभो नमो नमः श्वभ्यश्वपतिभ्यष्टभो नमः नमो भवाय रुद्राय नमः सर्वाय पशुपतये च नमो नीलग्रीवाय शितिकण्ठाय नमः कवर्धने संयुक्तकेशाय नमः सहस्राक्षाय शतधन्वने च नमो गिरिशाय शिवविष्टाय नमो मेढुष्टमाय श्रीमते च नमो रस्वाय वामनाय च नमो बृहदे च वर्षीय नमो वृद्धाय समृद्वने नमो अग्रियाय च प्रथमाय माशवे चाचिराय नमः शीघ्रियाय च शेप्याय च नमो ऊर्म्याय च वत्वन्याय नमः सोदस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय याम्याश्रवाय च नमः आशुषेनाय च आसुरधाय च नमः शूराय च अवविन्दते च नमो वर्मिणे च वरोधने च नमो बिल्मिने च कवचने च नमः स्मृताय च स्वसेनाय च नमो दन्दुभ्याय च हणन्याय च नमो दृष्टवे च प्रमुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शुद्धिमते च नमस्तीक्ष्मे च वैचागितिने श्रमत्वायुधाय च सुधन्वने श्रमसत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सोद्याय च सरस्याय च नमो नाद्याय च वैशुन्दाय च नमः कूप्याय च वट्याय च नमो वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेस्प्याय च नमो वास्तव्याय च वास्तुपाय च हरों हर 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 काल हर दुःख हर हरों हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो
मंत्रे दहनीयते तमो वृक्षेभ्यो अरिकेशेभ्यो नमस्ताराय नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्ध्याय च गूल्याय च नमः पार्याय च वार्याय च प्रतराय च नमः प्रतरनाय चोत्तरनाय च नमः आधार्याय च लाद्याय च नमः शिष्याय च वेण्याय च नमः सिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपद्याय च नमः किगुंशिलाय च क्षेगनाय च नमः कवर्धिने च बलस्तये च नमो गोष्ठ्याय च कृष्ट्याय च नमः तल्प्याय च गेष्ट्याय च नमः काट्याय च गह्वरेष्टाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च हृदस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमो ऊर्म्याय च सूर्म्याय च नमः प्रणाय च वर्णसज्जाय च नमो पगुरमानाय च विघ्नते च नमः आक्षिदते च प्रक्षिदते च नमो वक्किरकेभ्यो देवानागुंहृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धतस्पते दरिद्रनीललोहित येषां पुरुषाणाम् येषां पशूनां माभेर्म रोमो येषां किञ्चनामवत् यातेर्द्रशिवातनो शिवा विश्वाः भेदति शिवा रुद्रस्य भेषति त्वया नो जीवसे इमागं रुद्राय दवसेकवर्तिने क्षयद्वीराय प्रभरामहे मतिं यदानस्य मसद्युपदे चतुष्पदे विष्णं पुष्टं ग्रामे अस्मिन् अनातुरं मृडानुरुद्रोतनोमयस्कृति क्षयद्वीराय नमसामि देवते यश्चन्द्रयोष्टमुद्राजते पिता तदस्यामतौ रुद्रप्रीतौ मानो महान्तमुदमानो अर्भकं मान उक्ष्यन्त उदमान उक्षितं मानो वधेः पितरं मोतमातरं प्रियामानस्तनुवः रुद्ररीरिषः मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामिदो वदीर् अविस्मन्तो नमसामि धेमते आरार्ते गोघ्न उदपूर्षज्ञ क्षयद्वीराय सुन्नमस्मेते अस्तु रक्षाचनो अद्वितदेव ब्रूहिदाचन शर्म यस्तद्विपर्ह सुविस्तुतङ्गर्तसदं युवानं मृगण्णभि महुपद्मुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्व बन्धुसेनाः परिणोर्जस्रहेतरनुक्तवर्ष्वेदस्सदुर्मद्रघायोः अवस्थिरा मगवध्यसनुषमेढ्भस्तो गायतनयायुमडय मेढुष्णमशवदमशिवो नः सुमना भव परमे वृक्ष आयुधन्निदाय कृतिं वसाणाचरविनाकं बिभ्रदागहि विगिरितविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगुं एतयोन्यमस्मन्व बन्धुताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृते सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषागुं सहस्रयोजने वदन्वाणि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा शर्वाधाक्षमाचराः नीलग्रीवाश्चितिकण्ठादिवगुं रुद्रा उपस्थिताः ये वृक्षेषु तस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विद्यन्ति पात्रेषु भुजोजनान् ये पदां प्रतिरक्षय ऐलपदायव्यदः ये तीर्थानि प्रदन्ति सृगावन्तोऽन्यङ्गिनः य एतावन्तश्च भूयागुं तस्तदिशो रुद्रावितस्सिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिव्येषामन्नं वातो वर्षमसवस्तेभ्यो दश प्राचीर्दशदक्षिणाश प्रचेचीर्दशोदे चीर्दशोद्वास्तेभ्यो नमस्तेन वडयन्तु तेयं विष्णो यश्च नो द्वेषितं भोजं वे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकनिव बन्धनान् मृत्योर्मुक्तियमामृतात् यो रुद्रो अग्नव्योऽप्सुत ओषधीषु यो रुद्रो विश्वाभुवन विवेशस्मै रुद्राय नमो अस्तु कत्रुद्राय प्रदेशते मेडुष्टमाय तव्यसे ओदेमशन्दमगमृते सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु पुरुषो वै रुद्रस्तन्महो नमो नमः विश्वं भूतं बुहणं चित्तं बहुधाज्ञातं जायमानं जगत् सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु एते सहस्रमशं पाशा मृत्योर्मृत्याय हन्तवे तान् यज्ञश्रमायया सर्वान् व्यजामहे मृत्यवे स्वाहा प्राणानां घ्रन्दिरसरुद्रो मा विशान्तकः तेनान्येनान्त्यायस्व नमो रुद्राय विष्णवे मृत्युर्ने पाहि
सदाशिवों या देवी मधुकैटभप्रशमने या माहिषोन्मूलिनी या धूम्रेक्षणचण्डमुण्डदमने या रक्तबीजासिनी या शुम्भादिनि शुम्भदैत्यदमने या सिद्धलक्ष्मेश्वर सा चण्डेन भकोटिशक्तिसहिता मां पातु विश्वेश्वरी मातर्मे मधुकैटभग्निमहिषप्राणापहारोद्यमे हेला निर्मितधूम्रलोचनवदे एषण्डमुण्डार्दिनी निःशेषे कृतरक्तबीजतनुते नित्ये निशुम्भापहे शुम्भध्वं शनिसंहरासु दुरितं दुर्गे नमस्ते अम्बिके स्वर्णमन्त्रं समर्पयामि प्रदक्षिणपूर्वकनमस्कारम् ज्ञानिकांचं पापांचं जन्मांतर कृतांचं दक्षिण देव दक्षिण वदे वदे पापं पापज्ञानं पापात्मं पापं व्याधे वासरणागदोषान्ताशनं तस्मात् कारणभावेन रक्षमाहेश्वरे श्वेतावतारं प्रदक्षिणपूर्वकनमस्कारं समर्पयामि आन्दोलिकां समस्त शक्तोपचार मंत्रोपचार वेदोपचार पूजानि समर्पयामि पूजा क्रिया संपूर्ण मंत्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरे अद्वैतं मया देवा परिपूर्णं तदस्वदेन प्रातः भगवान् सर्वात्मक सर्वं श्री दत्तापराधुर्वन्दे चरणारविन्दार्पणमस्तु तदास्तु।